भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिता उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति